श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं षोडशाधिकशततमः सर्गः। एवमुक्त्वा तु वैदेही परुषं रोमहर्षणं राघवेण सरोषेण श्रुत्वा प्रत्यथिताभवत्। सा तदा श्रुतपूर्वं हि जने महति मैथिली श्रुत्वा भर्तुर्वचा घोरं लज्जया वनताभवत्। प्रविशन्तीव गात्राणि सर्वाणि सा जनकात्मजा वाक्षरैस्थैः सशल्येव भृशमश्रून्यपवर्तयन् ततो बाष्पपरिक्लिन्नं प्रमार्जन्ति स्वमाननं शनैर्गद्गदया वाचा भर्तारमिदमब्रवीत्। किं मामसदृशं वाक्यमीदृशं श्रोत्र दारुणं रुक्षं श्रावयसे वीर प्राकृतः प्राकृतामिव न तथास्मि मा बाहो यथा मामवगच्छसि। प्रत्ययं गच्छ मे स्वेन चारित्रेणैव ते शपे पृथक् स्त्रीणां प्रचारेण जातिं त्वं परिशङ्कसे। परित्यजैनां शङ्कां तु यदि तेऽहं परीक्षिता यदहं गात्र संस्पर्शं गतास्मि विवशा प्रभो कामकारो न मे तत्र दैवं तत्रापराध्यति। मददीनं तु यत्तन्मे हृदयं त्वयि वर्तते। पराधीनेषु गात्रेषु किं करिष्याम्यनीश्वरी सहसंवृद्धभावेन संसर्गेण च मानद। यदि तेऽहं न विज्ञाता हता तेनास्मि शाश्वतं। प्रेषितस्ते महावीरो हनुमानवलोककः लङ्कास्थाहं त्वया राजन् किं तदा न विसर्जिता। प्रत्यक्षं वानरस्यास्य तद्वाक्य समन्तरम् त्वया संतक्तया वीर त्यक्तं स्याञ्जीवितं मया। न वृता ते श्रमोऽयं स्यात् संशयेन्यस्य जीवितम् सुहृज्जन परिक्लेशो न चायं विफलस्तव। त्वया तु नृपशार्दूल रोषमेवानुवर्तत। लघुनेव मनुष्येण स्त्रीत्वमेव पुरस्कृतम्। अपदेशोमि जनकान् नोपतिर्वसुधातलां मम वृत्तं च वृत्तज्ञ बहुतेन पुरस्कृतं। न प्रमाणीकृतः पाणि बाल्ये मम विपीडितः। मम भक्तिश्च शीलञ्च सर्वं ते पृष्ठतः कृतम् इति ब्रुवन्ती रुदति बाष्पगद्गदभाषिणी। उवाच लक्ष्मणं सीतादीनं ध्यानपरायणम् चिता मे कुरु सौमित्रे व्यसनस्यास्य भेषजं। मिथ्यापवादोपहता नाहं जीवितुमुत्सहे। अप्रीतेन गुणैर्भर्त्रा त्यक्ताया जनसंसदि या क्षमा मे गतिर्गन्तुं प्रवेक्ष्ये हव्यमा वाहनम्। एवमुक्तस्तु वैदेह्या लक्ष्मणः परवीरः अमर्षवशमापन्नो राघवं समुदैक्षत। स विज्ञाय मनश्चन्दं रामस्याकर सूचितं चितां चकार सौमित्रिर् मते रामस्य वीर्यवान्। न हि रामं तदा कश्चित् कालान्तकयमोप मोपमम् अनुनेतुमतो वक्तुं द्रष्टुं यशकत्सुहृत् अधोमुखं स्थितं रामं ततः कृत्वा प्रदक्षिणम्। उपावर्तत वैदेही दीप्यमानं हुताशनम्।
प्रणम्य दैवतेभ्यश्च ब्राह्मणेभ्यश्च मैथिली बद्धाञ्जलिपुटा चेतमुवाचाग्निसमीपतः यथा मे हृदयं नित्यं नापसर्पति राघवान् तथा लोकस्य साक्षी मां सर्वतः पातु पावकः यथा मां शुद्धचारित्रां दुष्टां जानाति राघवः तथा लोकस्य साक्षी मां सर्वतः पातु पावकः कर्मणा मनसा वाचा यथा नाचिराम्यहं नातिचराम्यहं राघवं सर्वधर्मज्ञं तथा मां पातु पावकः आदित्यो भगवान् वायु दिशश्चन्द्रस्तथैव च ऊहश्चापि तथा सन्ध्ये रात्रिश्च पृथिवी तथा यतान्येऽपि विजानन्ति तथा चारित्रसंयुताम् एवमुक्त्वा तु वैदेही परिक्रम्य हुताशनं विवेशज्वलनं दीप्तं निःशङ्केनान्तरात्मनां जनश्च सुमहांस्तत्र बालवृद्धसमाकुलः ददर्श मैथिलीं दीप्तां प्रविशन्तीं हुताशनं सातप्तनवहे माता सातप्तनवहे माभा तप्तकाञ्चनभूषणा पपात ज्वलनं दीप्तं सर्वलोकस्य सन्निधौ ददृशुस्तां विशालाक्षीं पतन्तीं हन्यवाहनं हव्यवाहनं सीतां सर्वाणि रूपाणि स्वमेधिनिभां तदा ददृशुस्तां महाभागां प्रविशन्तीं हुताशनं ऋषयो देवगन्धर्वा यज्ञे पूनाहुतिमिव प्रचुक्रुषु स्त्रियः सर्वास्तां दृष्टा हन्यव हव्यवाहने पतन्तीं संस्कृतां मन्त्रीर् वसोर्धारामिवाध्वरे ददृशुस्तां त्रयो लोका देवगन्धर्वदानवाः शप्तां पतन्तीं निरये त्रिदिवा देवतामिव तस्यामग्निं विशन्त्यां तु आहेति विपुलस्वन रक्षसां वानराणां च सम्बभूवाद्भुतो भूतो मम भूतोपमः रक्षसां वानराणां च सम्बभूवाद्भुतोपमः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे षोडशाधिक शततमः सर्गः।